एष रेडियो नेपालः सम्प्रति समाचाराः श्रूयन्ताम्। प्रवाचकः उपेन्द्र दाहालः। सर्वकारेण एनसेल संस्थायाः अंशभागितायाः क्रय विक्रयणयोः सम्बन्धे उत्थितं प्रश्नम् अध्येतुम् उच्चस्तरीया समिति संघटिता वर्तते। सिंहप्रासादवर्तिनी प्रधानमन्त्री कार्यालये ह्य उपविष्टेन मन्त्रिपरिषदः उपवेशेन पूर्व महालेखा परीक्षकस्य टंकमणि शर्मणः संयोजकत्वे पञ्चसदस्यां समितिं संघटयितुम् निर्णीतं वर्तते। समितेः सदस्येषु सर्वकारस्य सचिवः फणीन्द्र गौतमः, संचार सूचना प्रविधि मन्त्रालयस्य सहसचिवः बाबुराम भण्डारी, अर्थ मन्त्रालयस्य सहसचिव रितेश कुमार साक्य, आइक्यान संस्थाया अध्यक्ष सुजन कुमार काफ्ले च सन्ति। समित्यै 30 दिनानाम् अभ्यन्तरे एनसेल संस्थायाः अंशभागितायाः विक्रयणस्य सम्बन्धे अधीत्य सर्वकाराय प्रतिवेदनम् अर्पयितुं समयः प्रदत्तोऽस्तीति सर्वकारस्य प्रवक्ता संचार सूचना प्रविधि मन्त्री च रेखा शर्मा अज्ञापयत्। एवमेव मन्त्रिपरिषदः उपवेशेन पेयजल शुल्क निर्धारण योगस्य अध्यक्षे रुद्रप्रसाद गौतमं नियोक्तुं निर्णीतम् अस्ति। पाटनवर्तिना उच्च न्यायालयेन एनसेल दूरसञ्चार सेवा संस्थायाः अंशभागितायाः क्रयणं विक्रयणं च न कर्तुं न कारयितुं च संस्थान पञ्जीकरण कार्यालयस्य नाम्नि अल्पकालिकः अन्तरिमादेशः प्रदत्तोऽस्ति। न्यायाधीशस्य पुरुषोत्तम प्रसाद ढकालस्य न्यायपीठेन कृताश्च एनसेल संस्थायाः अंशभागिताः मार्गशीर्ष मासस्य 25 दिवसं यावत् पञ्जीकरण पुस्तिकायां न पञ्जीकर्तुं कारयितुं च संस्थान पञ्जीकरण कार्यालयस्य नाम्नि ह्य अल्पकालिकः अन्तरिमादेशः प्रदत्तो वर्तते। आदेशे आदेशाभियाचन निवेदकः विपक्षी च उभयं पक्षम् अस्यैव मार्गशीर्ष मासस्य 25 दिवसाय विमर्शनस्य कृते आहूतं वर्तते। उच्च न्यायालयेन अंशभागितायाः क्रय विक्रयणयोर्विषये कोऽपि निर्णयः वितोऽस्ति चेत् तमपि सहैव गृहीत्वा आगमनीयम् इत्युक्त्वा आदिष्टमस्ति। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः निगदति नेपालं निवेशनस्य गन्तव्य राष्ट्रं निर्मातुम् आवश्यकं विधिगतं नीतिगतं च आधारं निर्मातुं सर्वकारः प्रतिबद्धो वर्तते। राष्ट्रिय व्यावसायिकाग्रेसरता संस्थया ह्य राजधान्याम् आयोजितं द्विदिवसीयं चतुर्थं दायित्ववाही व्यवसाय सम्मेलनम् उद्घाटयन् प्रधानमन्त्री प्रचण्डः अर्थतन्त्रं गतिशीलं विधातुं सर्वकारेण विभिन्न आर्थिक कार्यक्रमाः अग्रे सारिताः सन्तीति प्रावोचत्। संयुक्त अरब इमिरेट्स देशे सम्प्रत्येव आयोजिते व्यावसायिक शिखर सम्मेलने आत्मना नेपालं निवेशनस्य गन्तव्य राष्ट्रं निर्मातुम् अनुरुद्धमिति चर्चयन् प्रधानमन्त्री दाहालः नेपालं व्यावसायिक रूपेण सफलं विधातुं सर्वैः सम्बद्ध पक्षैः दायित्ववद्भिः भाव्यमिति बलं प्रादात्। प्रधानमन्त्री प्रचण्डः सुशासनाय भ्रष्टाचारस्य नियन्त्रणाय च सर्वकारेण चालितेभ्यः कार्येभ्यः समेषां सहयोगाय अन्वरुणत्। तथ्याङ्केषु अर्थतन्त्रे सुधारस्य अनुभूतौ सत्यामपि जनतायाम् आशायाः सञ्चारं प्रसारयितुम् अतिरिक्त परिश्रमस्य अपेक्षाया परिस्थितिरस्तीति असौ अवोचत्। ह्य एव माओवादी केन्द्रस्य काष्ठमण्डपस्य तारकेश्वर नगर स्तरीय कार्यकर्तृ मेलने प्रशिक्षण कार्यक्रमे च प्रधानमन्त्री प्रचण्डः अगदत् भ्रष्टाचारस्य विपुल घटनानाम् अनुसन्धानं प्रारभ्य सुशासनम् अतिरिक्तोच्चतायां प्रापयितुं प्रयासः विद्यमानोऽस्ति। प्रधानमन्त्री प्रचण्डः अगदत् भ्रष्टाचारस्य विरोधिनी अभियाने सुशासनं संस्थापयितुं च सर्वकारेण न विश्रम्यते। राष्ट्रिय सूचना आयोगेन स्वस्य 15 वार्षिक प्रतिवेदनं प्रधानमन्त्रिणः पुष्पकमल दाहाल प्रचण्डस्य समक्षम् अर्पितं वर्तते। आयोगस्य प्रमुख सूचनायुक्तः महेन्द्रमान गुरुङ ह्य बालुवाटारवर्तिनी प्रधानमन्त्री निवासं प्राप्य प्रधानमन्त्रिणे प्रचण्डाय आयोगस्य गतार्थिक वर्षीयं वार्षिकं प्रतिवेदनम् अर्पयत्। आयोगेन प्रतिवर्षं विहितानां कार्याणां वार्षिकं प्रतिवेदनं प्रधानमन्त्रिणः माध्यमेन संसदि प्रस्तुतेः सांविधानिकी व्यवस्था वर्तते।
राष्ट्रपतेः रामचन्द्र पौडेलस्य समक्षं राष्ट्रिय मानवाधिकारायोगेन गतार्थिक वर्षस्य वार्षिकं प्रतिवेदनं प्रस्तुतं वर्तते। शीतलनिवासवर्तिनी राष्ट्रपति भवने गतदिने आयोजिते समारोहे आयोगस्य अध्यक्ष तब बहादुर मगर राष्ट्रपतेः समक्षम् आयोगस्य वार्षिकं प्रतिवेदनं प्रास्तोत्। प्रतिवेदनं गृह्णन् राष्ट्रपतिः पौडेलः सर्वैः मानवाधिकाराणाम् उपभोगस्य अवसरः प्राप्तव्यः इत्यत्र बलं प्रादात्। राष्ट्रपतिना उक्तम् लोकतान्त्रिक शासन प्रणाली नागरिक स्वतन्त्रता मौलिकाधिकार वयस्क मताधिकार पूर्ण संचार स्वतन्त्रता सहिताः आधारभूताः लोकतान्त्रिक मूल्यमान्यताः व्यवहारे क्रियान्वीय मानवाधिकाराणां परिपालनायाः संस्कृतेः निर्माणार्थं सर्वैः प्रवर्तितव्यम्। आयोगस्य अध्यक्ष तब बहादुर मगर अगदद मानवाधिकाराणां संरक्षणाय संवर्धनाय च आयोगेन राष्ट्रियान्तरराष्ट्रिय स्तरयोः सम्बद्ध निकायैः सह समन्वय सहकार्ये कृत्वा कार्याणि सम्पादितानि सन्ति। प्रधान न्यायाधीशः विश्वम्भर प्रसाद श्रेष्ठः कथयति न्यायपालिका सम्प्रति स्वस्य लय अग्रे वर्धितास्ति। नुवाकोट जनपद न्यायालयस्य नूतनं भवनं ह्यः उद्घाटयन् प्रधान न्यायाधीशः श्रेष्ठः अभाषत न्यायपालिकातः प्रवाह्यमाना सेवा समय सापेक्ष रूपेण परिवर्तितास्ति। प्रविधेः उपयोगेन सेवा प्रवाहे सक्रियता च आनीता वर्तते। प्रधान न्यायाधीशः श्रेष्ठः न्यायपालिका न्याय समेषां प्राप्तिं सुनिश्चेतुं सुशासनस्य प्रत्याभूत्या विश्वासयोग्यां न्यायप्रणालीं विकसयितुं च प्रतिबद्धोऽस्तीति उदयिरयत्। नेकपा एमाले दलस्य अध्यक्ष केपी शर्मा ओली भाषते दलेन प्रारब्धा झुलाघाट चिवा भन्ज्याङ समृद्धये संकल्प यात्रा लोकतान्त्रिकाचरणं प्रणालीं च सुदृढे विधातुं च वर्तते। अभियानस्य क्रमे ह्यः मध्य पर्वतीय राजमार्गस्य पोखरा महानगरपालिकायाः 25 वडा क्षेत्रस्य हेम्जा स्थाने आयोजितं कार्यक्रमं सम्बोधयन् अध्यक्षः ओली राष्ट्रियतायै सुशासनाय समृद्धये च अभियानं प्रभावकारी सम्भूतमिति न्यश्चिनोत्। अध्यक्षः ओली अभियानस्य क्रमे देशस्य विभिन्न क्षेत्राणां जनतया सह प्रत्यक्षं संवादेन जनतायाः समस्यानां विकास निर्माणस्य आवश्यकतायाश्च विषयेषु संसूचनस्य कार्यं जायमानमस्तीति अवोचत्। विराटनगर महानगरपालिकायाः 7 वडा क्षेत्रवर्तिनी 7 घुम्ती स्थाने विद्यमाने जीर्ण वस्तु सञ्चयनागारे दुरापन्नेन अग्निदाहेन मृतानां जनानां संख्या 3 प्राप्तास्ति। बुधवासरे सञ्चयनागारे दुरापन्नेन अग्निदाहेन विराटनगर महानगरपालिकायाः 6 वडा क्षेत्रस्य 44 वर्षीयो दीपक मण्डलः 55 वर्षीया सुशीला पासवान च तस्मिन्नेव दिने 64 वर्षीया सुनीता कामत च काष्ठमण्डपस्य कीर्तिपुरस्थिते दहनोपचार चिकित्सालये उपचारस्य क्रमे ह्यो मृताः इति मोरङ जनपद प्रहरी कार्यालयस्य प्रहरी नायब उपरीक्षक रञ्जन कुमार दाहालः अज्ञापयत्। अत्रान्तरे अग्निदाहेन मृतानां जनानां पीडित परिवारेभ्यः आहतेभ्यश्च विराटनगर महानगरपालिकया साहाय्यं प्रदास्यते। महानगरपालिकायाः विपद व्यवस्थापन कोषात् व्ययीकरणत्वेन मृतानां जनानां परिवारेभ्यः प्रतिजनं लक्ष्यम् आहतानां जनानां उपचाराय प्रतिव्यक्ति 50,000 च रूप्यकाणि साहाय्यस्वरूपेण प्रदास्यन्ते इति महानगरस्य प्रमुख नागेश कोइराला असूचयत्। संसदीय श्रवण समित्या पोर्चुगल देशस्य कृते नेपाली राजदूताय परामृष्टस्य सनिल नेपालस्य श्रवणम् अद्य विधीयते। श्रवण समिते ह्य उपविष्टेन उपवेशेन अद्य पोर्चुगल देशे नेपाली राजदूतावासस्य सञ्चालनस्य विषये परराष्ट्रमन्त्रिणा एनपी साउद इत्यनेन सह विमृष्टुम् प्रस्तावितस्य राजदूतस्य विरुद्धे प्राप्त निवेदनानां विषये निवेदकैः सह विमृष्टुम् राजदूते प्रस्तावितस्य नेपालस्य श्रवणं विधातुं च निर्णीतं वर्तते इति समाचाराः।